ರೇ ಧಾತ್ಮರಾತ್ಮಾನಂ ಆತ್ಮಾನಂ ಅವಸಾದಯೇ ಧಾತ್ಮೈವರಾತ್ಮನೋ ಬಂದು ಆತ್ಮೈವರಿ ಪುರಾತ್ಮನಃ ಅಂತ ಅಂದಾಗ ಯಾವುದನ್ನೂ ಗೆಲ್ಲಬಹುದು ನನ್ನ ಕೈಯಲ್ಲಿದೆ ಅಂತ ನಂಬುವಂಥದ್ದು ಮ್ಯಾನ್ ಮೇಕಿಂಗ್ ಮೆಸೇಜ್ ಇರುವಂಥದ್ದು ಭಗವದ್ಗೀತೆಯಲ್ಲಿ विषादयोगः कृतराश्रौवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतालीत्सवः मामक पाण्डवा चैवकसञ्जया सञ्जय उवाच पाण्डवानेकं नन्दुर्योधनस्तदा आचार्यं राजा राजावचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमहती चो लुराण्डुमलपुत्रेण शिष्येण धीमता अत्र शूरामयेश्वासीमाजुव समायुलीयुधारो विराटश्च त्रिपदश्च महारथः दृष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् उरुजिकुङ्कोजश्च श्रीकश्च नरपुण्डवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रोद्रौपदेयाश्च सर्व महारवः विशिष्टाय तानि बोधनिरुत्तमा नायका मम सैन्यस्य सङ्ग्रातं तान् प्रीमिरे भवान् भीष्मश्च कर्णश्च स्पर्शमिति जयः अश्वत्थामालिकर्णश्च सौमदतिस्तथैव च अन्ये च े दट्टजीविता नानाशस्त्रप्रहणाः सर्वे युद्धविशालदा अपर्याप्तं बलम् बलं भीष्वामिलक्षितम् पर्याप्तं कृतमेतेषां बलं भीष्वामिलक्षितम् अयनेषु च सर्वेषु यथाभागमवस्रिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सन्धनहर्षं गुरुवृद्ध विरामः सिंहनादं विनद्युचै शङ्खं दद्म प्रतापवान् यश्च प्रणवानक गोमुखा सहसैवन्त स शब्दोऽस्तु मुलोऽभवत् श्वेतैर्भेयुते महती स्यन्दने स्थितौ माधवा पाण्डवाश्चैव्यौ शङ्कौ प्रध्वतुः पा च जन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौरवं दद्मो महाशङ्कं भीमकर्मारुपोदरः अनन्तविरयं राजात्रो युधिष्ठिरः नकुलसहदेवश्च प्रकुलसहदेवश्चाणि पुष्पकौ काश्यश्च परमेश्वासः शिकडी च महारथः ऋषनिम्नो विराटश्च साजनीश्चपराजितः द्रुपदो द्रौपदेयाश्च सर्वे सह सौभद्रश्च महाबाहुः शङ्कादग्नो पृथक् पुतक पृथक् पुतक सदोषो नातराष्ट्राणा पृथिवीं व्यवस्थितान् दृष्ट्वा जातराष्ट्रान्नपि ध्वजः प्रवृत्ते शस्त्रसम्पाते धनृत्यमरमाण्डवः केशं प्रदावाक्यम् निलमा अर्जुन अवदत् सेनायोर्मयोरमध्ये रथं स्थापय मे च तथा यावदेतानि निरीक्षेहं युद्धसामनावस्थितान् कृमया सहयोद्ध्यं अस्मिन् रणसमुद्यमे यस्य मानान्नेक्षेहं ययेन्द्रसमागतः राजराष्ट्रस्य ुद्धे प्रियचिरीशवः सञ्जय उवाच एव ऋषि केशेन भारत सेनयोर्वयोर्मध्ये सा परित्वा रतोत्तमं भीष्मद्रोणारमुतः च महीक्षिताम् उवाच पार्थपश्येतान् समवेतान्नुमिरे तत्रा पश्यसि तान् पार्थ न त पिता महान् आचार्या मातलान् राजन् पुत्रान् पौत्रान् सखीं सतां श्वशुरान् श्रेयुरुभयोरपिष्येयः सर्वान् बन्धून् कृपया परया विष्टो परयाविष्टो विषीर्निब्रवीत् अर्जुन उवाच ष्टेवं स्वी समुपस्थितं श्रीगन्ति मम गात्राणि मुखं च परिशिष्यति एतदृश्च शरीरे मे रोमार्षश्च जायते प्राण् न च शक्नोम्यवस्थातुं मे मनः निमित्तानि च पश्यामि विपरीतानि चैष वा न च श्रेयोनु पश्यामि अथवा स्वजनमाहवे न कांश्रेयं कृष्ण न च राजंसुखानि च किं नो राजेन गोविन्द किं भोगे जीवितेन वा येषामध्ये नो राज्यं भोगासुखानि च युद्धे प्राणस्तत्त्वादनानि च आचार्यपितर पुत्र सतैव च पितामह मातुला श्वशुरा पौत्रा शालासम्बन्धिनस्तथा एतानन्तुमिच्छामि नरोपि मधुसूदना अपि त्रैलोक्यराज्यस्य एतो किं नो मही कृते निहत्य रातराष्ट्राति सनादना पापमेवाश्रयत्यस्मान्तायिनः तस्मानाह वयं हन्तुं रातराष्टान्महाभवान् स्वजलम् एतवा सुखिनस्याम माधवा यद्यपि ते न पश्यन्ति लोकोपाध्येतनः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कथं न नेयमस्माभिः आपदस्मान्निवर्तितुं कुलक्षय कृतं दोषं प्रपक्षगिर्जनातनां कुलक्षये प्रणश्यन्ति सनातनः धर्मे नश्ये कुलं कृष्ण धर्मो विवतिता

उठ्साद्यंते जादि धर्माः उठ्स्राष्वताः उठ्सान्य पुलादर्माणाम् मनुष्यानाम जनाधना नरकेनियतं वासो भवतिक्य हुष्ष्रुमाः अभो बग्वा मुट्रापं तर्तुम् वेवसितावयं तर्त्त्यस्त लोगेना अंतुम्

श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम